शिवभुजङ्गप्रयातस्तोत्रं गळद्दानगण्डं मिळद्भृङ्गषण्डं चलच्चारुसुण्डं जगत्त्राणशौण्डं कनद्दन्तकाण्डं विपद्भङ्गचण्डं शिवप्रेमपिण्डं भजे वक्रतुण्डम् अनाद्यन्तमाद्यं परं तत्त्वमर्थं चिदाकारमेकं तुरीयं त्वमेयं हरिब्रह्ममृग्यं परब्रह्मरूपं मनोवागतीतं महशैवमीडे स्वशक्त्यादिशक्त्यन्तसिंहासनस्थं मनोहारि सर्वाङ्गरत्नादिभूषं जटाहिन्दुगङ्गा विराजत्सुमौलिं पराशक्तिमित्रं नमः पञ्चवक्त्रं शिवेशान तत्पुरुषाघोरवामादिभिः पञ्चभिर्हृन्मुखैः षड्भिरङ्गैः अनौपम्यषट्त्रिंशतिं तत्त्वविद्यामतीतं परं त्वां कथं वेत्ति को वा प्रवालप्रवाहप्रभाषोणमर्धं मरुत्वन्मणिश्रीमहस्याममर्धं गुणस्यूतमेतद्वपुश्चैवमन्तः स्मरामि स्मरापत्तिसम्पत्तिहेतुं स्वसेवा समायातदेवासुरेन्द्रा नमन्मौलिमन्दारमालाभिषिक्तं नमस्यामि शम्भो पदाम्भोरुहं ते भवाम्भोधिपोतं भवानीपि भाव्यं जगन्नाथ मन्नाथ गौरीसनाथ प्रपन्नानुकम्पिन् विपन्नातिहारिन् महासोममूर्ते समस्तैकबन्धो नमस्ते नमस्ते पुनस्ते नमोऽस्तु विरूपाक्ष विश्वेश विश्वादिदेव त्रयीमूलशम्भो शिव त्रयम्बकत्वं प्रसीद स्मरत्राहि पश्यावमुक्त्यै क्षमां प्राप्नुहि त्र्यक्षमां रक्ष मोहात् महादेव देवेश देवादिदेव स्मरारे पुरारे यमारे हरेति ब्रुवाणः स्मरिष्यामि भक्त्या भवन्तं ततो मे दयाशीलदेव प्रसीद त्वदन्यः शरण्यः प्रपन्नस्य नेति प्रसीद स्मरन्नेव हन्यास्तु दैन्यं न चेत्ते भवेद्भक्तवात्सल्यहानिः ततो मे दयालो दयां सन्निधेहि अयं दानकालस्त्वहं दानपात्रः भवानेव दाता त्वदन्यं न याचे भवद्भक्तिमेव स्थिरां देहि मह्यं कृपाशीलशम्भो कृतार्थोऽस्मि तस्मात् पशुं वेत्सि चेन्मां त्वमेवाधिरूढः कलङ्कीति वा मूर्ध्नि धत्से त्वमेव द्विजिह्वः पुनस्तेऽपि ते कण्ठभूषा त्वदङ्गीकृता सर्वेऽपि धन्याः न शक्नोमि कर्तुं परद्रोहलेशं कथं प्रीयसे त्वं न जाने गिरीश तदा हि प्रसन्नोऽसि कस्यापि कान्ता सुतद्रोहिणो वा पितृद्रोहिणो वा स्तुतिं ध्यानमर्चां यथावद्विधातुं भजन्नप्यजानन् महेशावलम्बे त्रसन्तं सुतं त्रातुमग्रे मृकण्डोर्यमप्राणनिर्वापणं त्वत्पदाब्जं शिरोदृष्टिहृद्रोगशूलप्रमेह ज्वरार्सो जरायक्ष्महि काविषार्तान् त्वमाद्योऽभिषग्भेषजं भस्मशम्भो त्वमुल्लङ्घयास्मान् वपुर्लाघवाय दरिद्रोऽस्म्यभद्रोऽस्मि भग्नोऽस्मि दूये विषण्णोऽस्मि सन्नोऽस्मि खिन्नोऽस्मि चाहं भवान् प्राणिनामन्तरात्मासि शम्भो ममाधिं न वेत्सि प्रभो रक्ष मां त्वं त्वदक्ष्णोः कटाक्षः पतेऽत्रयक्षयत्र क्षणं क्ष्मा च लक्ष्मी स्वयं तं वृणाते किरीटस्फुरच्चामरच्छत्रमाला कलाची गजक्षौमभूषा विशेषैः
भवान्यै भवायापि मात्रे च पित्रे मृडान्यै मृडायाप्यघग्नै मखग्ने शिवाङ्ग्यै शिवाङ्गाय कुर्मः शिवायै शिवायाम्बिकायै नमस्त्रयम्बकाय भवद्गौरवं मल्लघुत्वं विदित्वा प्रभो रक्ष कारुण्यदृष्ट्यानुगं मां शिवात्मानुभावस्तु तावक्षमोहं स्वशक्त्या कृतं मे पराधं क्षमस्व यदा कर्णरन्ध्रं व्रजेत् कालवाः द्विषत्कण्ठघण्टा घणत्कारनादः वृषाधि समारुह्य देवौपवाह्यं तदा वत्समाभिरिति प्रीणयत्वं यदा दारुणा भाषणा भीषणा मे भविष्यन्त्युपां ते कृतां तस्य दूताः तदा मन्मनस्त्वत्पदाम्भोरुहस्थं कथं निश्चलं स्यान्नमस्तेस्तु शम्भो यदा दुर्निवारव्यथोऽहं शयानो लुठन्निःश्वसन्निःसृता व्यक्तवाणिः तदा जघ्नुकन्या जटालङ्कृतं ते जटामण्डलं मन्मनो मन्दिरं स्यात् यदा पुत्रमित्रादयो मत्सकाशे रुदं त्यस्य हाकीदृशीयं दशेति तदा देवदेवेश गौरीश शम्भो नमस्ते शिवाये त्यजस्रं ब्रुवाणि यदा पश्यतां मामसौ वेत्ति नास्मानयं श्वास एवेति वाचो भवेयुः तदा भूतिभूषं भुजङ्गावनद्धं पुरारे भवन्तं स्फुटं भावयेयं यदा यातना देहसन्दोहवाही भवेदात्मदेहेन मोहो महान् मे तदा काशशीतांशु संकासमीश स्मरारे वपुस्ते नमस्ते स्मरामि यदा पारमच्छायमस्थानमद्भिर्जनैर्वा विहीनं गमिष्यामि मार्गं तदा तं निरुन्धन् कृतान्तस्य मार्गं महादेव मह्यं मनोज्ञं प्रयच्छ यदा रौरवादिस्मरन्नेव भीत्या व्रजां यत्र मोहं महादेव घोरं तदा मामहो नाथ कस्तारयिष्यत्यनाथं पराधीनमर्धेन्दुमौळे यदा श्वेतपत्रायतालङ्घ्य शक्तेः कृतान्ताद्भयं भक्तवात्सल्यभावात् तदा पाहि मां पार्वती वल्लभान्यं न पश्यामि पातारमेतादृशं मे इदानीं मृतिर्मे भवित्रीत्यहो सन्ततं चिन्तया पीडितोऽस्मि कथं मे हिमा भून्मृतौ भीतिरेष नमस्ते गतीनां गते नीलकण्ठ अमर्यादमेवाहमाबालवृद्धं हरन्तं कृतान्तं समीक्ष्यास्मि भीतः मृतौ तावकाङ्घ्र्यब्ज दिव्यप्रसादात् भवानीपते निर्भयोऽहं भवामि जराजन्मगर्भाधिवासादिदुःखान्यसह्यानि जह्यां जगन्नाथ देवा भवन्तं विना मे गतिर्नैव शम्भो दयालो न जागर्ति किं वा दयाते शिवायेति शब्दो नमः पूर्वयेष स्मरन् मुक्तिकृन्मृत्युहा तत्त्ववाची महेशा नमागान् मनस्थो वचस्तः सदा मह्यमेतत् प्रदानं प्रयच्छ त्वमप्यम्ब मां पश्य शीतांशुमौलिप्रिये भेषजं त्वं भवव्याधिशान्तौ बहुक्लेशभाजं पदाम्भोजपोते भवाब्धौ निमग्नं नयस्वाद्यपारम् अनुद्यल्ललाटाक्षि वह्निप्ररोहैरवामस्फुरच्चारु वामोरुशोभैः अनङ्गभ्रमद्भोगिभूषा विशेषैरचन्द्रार्धचूडैरलं देवतैर्नः अकण्ठे कळङ्कादनङ्गे भुजङ्गादपाणौ कपालादफालेन लाक्षात्
अमौलौ शशाङ्कादवामे कलत्रादहं देवमन्यं न मन्ये न मन्ये महादेव शम्भो गिरीश त्रिशूलिन् त्वयेदं समस्तं विभातीति यस्मात् शिवादन्यथा दैवतं नाभिजाने शिवोऽहं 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 यतो जायतेदं प्रपञ्चं विचित्रं स्थितं याति यस्मिन् यदेकान्तमन्ते स कर्मादिहीनः स्वयं ज्योतिरात्मा शिवोऽहं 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 किरीटे निशेषो ललाटे हुताशो भुजे भोगिराजो गले कालिमा च तनौ कामिनी यस्य तत्तुल्यदेवं न जाने न जाने न जाने न जाने अनेन स्तवेनादरादम्बिकेशं परां भक्तिमासाद्य यं ये नमन्ति मृतौ निर्भयास्ते जनास्तं भजन्ते हृदं भोजमध्ये सदासीनमीशं भुजङ्गप्रिया कल्पशम्भो मयैवं भुजङ्गप्रयातेन वृत्तेन क्लप्तं वरस्तोत्रमेतत् पठित्वोरुभक्त्या वरस्तोत्रमेतत् पठित्वोरुभक्त्या सुपुत्रायुरारोग्यमैश्वर्यमेति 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 इति श्रीमदादिशङ्कराचार्य विरचित शिवभुजङ्गप्रयातस्तोत्रम्।